अहमस्मि प्रथमजातस्याः हाउ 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 सेतोंस्तर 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 दुस्तरान् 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 अक्रोधेन क्रोधम् अक्रोधेन क्रोधम् अक्रोधेन क्रोधम् हाउ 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 पूर्वं देवेभ्यो अमृतस्य नामाः हाउ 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 सेतोंस्तर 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 दुस्तरान् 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 श्रद्धया श्रद्धाम् श्रद्धया श्रद्धाम् श्रद्धया श्रद्धाम् हाउ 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 यो मा ददाति स देवमावाहात् हाउ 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 सेतोंस्तर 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 दुस्तरान् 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 सत्येनानृतम् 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 हाउ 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 अहमन्नमन्नमदन्तमाद्मि हाउ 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 वा येषा गतिः येषा गतिः येषा गतिः एतदमृतम् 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 स्वर्गच्छ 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 ज्योतिर्गच्छ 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 सेतुं स्थित्वा चतुराः विहाय वाय विहाय वाय विहाय वाय विहाय वाय विहाय वाय विहाय वाय कायानश्चाय त्राहाभूवत् भूतायि सदा पार्थसाखा कायाशचाय ष्ठाया वार्ता विहाय वाय विहाय वाय विहाय वाय विहाय वाय विहाय वाय विहाय वाह औह वा ये सय्यमन्नव्याय मन्वियमन्नसामाय मन्ये केचो दरसर्पिणस्तेभ्यो